ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोररूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरा मरण भय हूं हूं फट स्वाहा। अनंता घोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोररूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरा मरण भय हूं हूं फट स्वाहा। अनंता घोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोररूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरा मरण भय हूं हूं फट स्वाहा। अनंता घोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोररूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरा मरण भय हूं हूं फट स्वाहा। अनंता घोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोररूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरा मरण भय हूं हूं फट स्वाहा। अनंता घोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोररूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरा मरण भय हूं हूं फट स्वाहा। अनंता घोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय। मन्त्रकोटिप्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोररूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरामरण भय हूं हूं फट् स्वाहा। अनंताघोर ज्वर मरण भयक्षय कुष्ठव्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोररूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरामरण भय हूं हूं फट् स्वाहा। अनंताघोर ज्वर मरण भयक्षय कुष्ठव्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोररूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरामरण भय हूं हूं फट् स्वाहा। अनंताघोर ज्वर मरण भयक्षय कुष्ठव्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोररूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरामरण भय हूं हूं फट् स्वाहा। अनंताघोर ज्वर मरण भयक्षय कुष्ठव्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोररूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरामरण भय हूं हूं फट् स्वाहा। अनंताघोर ज्वर मरण भयक्षय कुष्ठव्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोररूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरामरण भय हूं हूं फट् स्वाहा। अनंताघोर ज्वर मरण भयक्षय कुष्ठव्याधिविनाशाय शाकिनी डाकिनी ब्रह्मराक्षस दैत्यदानवबन्धनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोररूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरा मरण भय हूं हूं फट् स्वाहा। अनंता घोर ज्वर मरण भयक्षय कुष्ठव्याधिविनाशाय शाकिनी डाकिनी ब्रह्मराक्षस दैत्यदानवबन्धनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोररूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरा मरण भय हूं हूं फट् स्वाहा। अनंता घोर ज्वर मरण भयक्षय कुष्ठव्याधिविनाशाय शाकिनी डाकिनी ब्रह्मराक्षस दैत्यदानवबन्धनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोररूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरा मरण भय हूं हूं फट् स्वाहा। अनंता घोर ज्वर मरण भयक्षय कुष्ठव्याधिविनाशाय शाकिनी डाकिनी ब्रह्मराक्षस दैत्यदानवबन्धनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोररूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरा मरण भय हूं हूं फट् स्वाहा। अनंता घोर ज्वर मरण भयक्षय कुष्ठव्याधिविनाशाय शाकिनी डाकिनी ब्रह्मराक्षस दैत्यदानवबन्धनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोररूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरा मरण भय हूं हूं फट् स्वाहा। अनंता घोर ज्वर मरण भयक्षय कुष्ठव्याधिविनाशाय शाकिनी डाकिनी ब्रह्मराक्षस दैत्यदानवबन्धनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोररूपाय रथ रथ तंत्र तंत्र चट चट कह कह कह। मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरामरण भय हूं हूं फट् स्वाहा। अनंता घोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोर रूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरामरण भय हूं हूं फट् स्वाहा। अनंता घोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोर रूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरामरण भय हूं हूं फट् स्वाहा। अनंता घोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोर रूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरामरण भय हूं हूं फट् स्वाहा। अनंता घोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोर रूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरामरण भय हूं हूं फट् स्वाहा। अनंता घोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोर रूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरामरण भय हूं हूं फट् स्वाहा। अनंता घोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं। असुर अघोर रूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरा मरण भय हूं हूं फट स्वाहा। अनंता घोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी नाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोर रूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरा मरण भय हूं हूं फट स्वाहा। अनंता घोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी नाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोर रूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरा मरण भय हूं हूं फट स्वाहा। अनंता घोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी नाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोर रूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरा मरण भय हूं हूं फट स्वाहा। अनंता घोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी नाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोर रूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरा मरण भय हूं हूं फट स्वाहा। अनंता घोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी नाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोर रूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरा मरण भय हूं हूं फट स्वाहा। अनंता घोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी नाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय। हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोररूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरामरण भय हूं हूं फट् स्वाहा। अनंता घोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोररूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरामरण भय हूं हूं फट् स्वाहा। अनंता घोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोररूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरामरण भय हूं हूं फट् स्वाहा। अनंता घोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोररूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरामरण भय हूं हूं फट् स्वाहा। अनंता घोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोररूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरामरण भय हूं हूं फट् स्वाहा। अनंता घोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोररूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरामरण भय हूं हूं फट् स्वाहा। अनंता घोर ज्वर मरण भयक्षय कुष्ठव्याधिविनाशाय शाकिनी डाकिनी ब्रह्मराक्षस दैत्यदानवबन्धनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोर रूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरा मरण भय हूं हूं फट् स्वाहा। अनंता घोर ज्वर मरण भयक्षय कुष्ठव्याधिविनाशाय शाकिनी डाकिनी ब्रह्मराक्षस दैत्यदानवबन्धनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोर रूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरा मरण भय हूं हूं फट् स्वाहा। अनंता घोर ज्वर मरण भयक्षय कुष्ठव्याधिविनाशाय शाकिनी डाकिनी ब्रह्मराक्षस दैत्यदानवबन्धनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोर रूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरा मरण भय हूं हूं फट् स्वाहा। अनंता घोर ज्वर मरण भयक्षय कुष्ठव्याधिविनाशाय शाकिनी डाकिनी ब्रह्मराक्षस दैत्यदानवबन्धनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोर रूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरा मरण भय हूं हूं फट् स्वाहा। अनंता घोर ज्वर मरण भयक्षय कुष्ठव्याधिविनाशाय शाकिनी डाकिनी ब्रह्मराक्षस दैत्यदानवबन्धनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोर रूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरा मरण भय हूं हूं फट् स्वाहा। अनंता घोर ज्वर मरण भयक्षय कुष्ठव्याधिविनाशाय शाकिनी डाकिनी ब्रह्मराक्षस दैत्यदानवबन्धनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोर रूपाय रथ रथ तंत्र तंत्र चट चट कह कह कह। मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरामरण भय हूं हूं फट् स्वाहा। अनंता घोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोर रूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरामरण भय हूं हूं फट् स्वाहा। अनंता घोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोर रूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरामरण भय हूं हूं फट् स्वाहा। अनंता घोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोर रूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरामरण भय हूं हूं फट् स्वाहा। अनंता घोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोर रूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरामरण भय हूं हूं फट् स्वाहा। अनंता घोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोर रूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरामरण भय हूं हूं फट् स्वाहा। अनंता घोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं। अघोर रूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरामरण भय हूं हूं फट स्वाहा। अनंता घोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोर रूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरामरण भय हूं हूं फट स्वाहा। अनंता घोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोर रूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरामरण भय हूं हूं फट स्वाहा। अनंता घोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोर रूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरामरण भय हूं हूं फट स्वाहा। अनंता घोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोर रूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरामरण भय हूं हूं फट स्वाहा। अनंता घोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोर रूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरामरण भय हूं हूं फट स्वाहा। अनंता घोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय। हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोररूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरा मरण भय हूं हूं फट् स्वाहा। अनंता घोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोररूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरा मरण भय हूं हूं फट् स्वाहा। अनंता घोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोररूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरा मरण भय हूं हूं फट् स्वाहा। अनंता घोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोररूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरा मरण भय हूं हूं फट् स्वाहा। अनंता घोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोररूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरा मरण भय हूं हूं फट् स्वाहा। अनंता घोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोररूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरा मरण भय हूं हूं फट् स्वाहा। अनंता घोर ज्वर मरण भय क्षय। कुष्ठव्याधिविनाशाय शाकिनी डाकिनी ब्रह्मराक्षस दैत्यदानवबन्धनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोररूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरामरण भय हूं हूं फट् स्वाहा। अनंता घोर ज्वर मरण भयक्षय कुष्ठव्याधिविनाशाय शाकिनी डाकिनी ब्रह्मराक्षस दैत्यदानवबन्धनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोररूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरामरण भय हूं हूं फट् स्वाहा। अनंता घोर ज्वर मरण भयक्षय कुष्ठव्याधिविनाशाय शाकिनी डाकिनी ब्रह्मराक्षस दैत्यदानवबन्धनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोररूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरामरण भय हूं हूं फट् स्वाहा। अनंता घोर ज्वर मरण भयक्षय कुष्ठव्याधिविनाशाय शाकिनी डाकिनी ब्रह्मराक्षस दैत्यदानवबन्धनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोररूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरामरण भय हूं हूं फट् स्वाहा। अनंता घोर ज्वर मरण भयक्षय कुष्ठव्याधिविनाशाय शाकिनी डाकिनी ब्रह्मराक्षस दैत्यदानवबन्धनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोररूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरामरण भय हूं हूं फट् स्वाहा। अनंता घोर ज्वर मरण भयक्षय कुष्ठव्याधिविनाशाय शाकिनी डाकिनी ब्रह्मराक्षस दैत्यदानवबन्धनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोररूपाय रथ रथ तंत्र तंत्र चट चट कह कह कह। मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरामरण भय हूं हूं फट् स्वाहा। अनंताघोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोर रूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरामरण भय हूं हूं फट् स्वाहा। अनंताघोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोर रूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरामरण भय हूं हूं फट् स्वाहा। अनंताघोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोर रूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरामरण भय हूं हूं फट् स्वाहा। अनंताघोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोर रूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरामरण भय हूं हूं फट् स्वाहा। अनंताघोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोर रूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरामरण भय हूं हूं फट् स्वाहा। अनंताघोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर। अघोर रूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरा मरण भय हूं हूं फट स्वाहा। अनंता घोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोर रूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरा मरण भय हूं हूं फट स्वाहा। अनंता घोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोर रूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरा मरण भय हूं हूं फट स्वाहा। अनंता घोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोर रूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरा मरण भय हूं हूं फट स्वाहा। अनंता घोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोर रूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरा मरण भय हूं हूं फट स्वाहा। अनंता घोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोर रूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरा मरण भय हूं हूं फट स्वाहा। अनंता घोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय। हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोररूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरा मरण भय हूं हूं फट् स्वाहा। अनंताघोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोररूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरा मरण भय हूं हूं फट् स्वाहा। अनंताघोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोररूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरा मरण भय हूं हूं फट् स्वाहा। अनंताघोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोररूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरा मरण भय हूं हूं फट् स्वाहा। अनंताघोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोररूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरा मरण भय हूं हूं फट् स्वाहा। अनंताघोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोररूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरा मरण भय हूं हूं फट् स्वाहा। अनंताघोर ज्वर मरण भय क्षय। कुष्ठव्याधिविनाशाय शाकिनी डाकिनी ब्रह्मराक्षस दैत्यदानवबन्धनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोर रूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरा मरण भय हूं हूं फट् स्वाहा। अनंता घोर ज्वर मरण भय क्षय कुष्ठव्याधिविनाशाय शाकिनी डाकिनी ब्रह्मराक्षस दैत्यदानवबन्धनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोर रूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरा मरण भय हूं हूं फट् स्वाहा। अनंता घोर ज्वर मरण भय क्षय कुष्ठव्याधिविनाशाय शाकिनी डाकिनी ब्रह्मराक्षस दैत्यदानवबन्धनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोर रूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरा मरण भय हूं हूं फट् स्वाहा। अनंता घोर ज्वर मरण भय क्षय कुष्ठव्याधिविनाशाय शाकिनी डाकिनी ब्रह्मराक्षस दैत्यदानवबन्धनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोर रूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरा मरण भय हूं हूं फट् स्वाहा। अनंता घोर ज्वर मरण भय क्षय कुष्ठव्याधिविनाशाय शाकिनी डाकिनी ब्रह्मराक्षस दैत्यदानवबन्धनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोर रूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरा मरण भय हूं हूं फट् स्वाहा। अनंता घोर ज्वर मरण भय क्षय कुष्ठव्याधिविनाशाय शाकिनी डाकिनी ब्रह्मराक्षस दैत्यदानवबन्धनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोर रूपाय रथ रथ तंत्र तंत्र चट चट कह कह कह। मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरामरण भय हूं हूं फट् स्वाहा। अनंताघोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोर रूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरामरण भय हूं हूं फट् स्वाहा। अनंताघोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोर रूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरामरण भय हूं हूं फट् स्वाहा। अनंताघोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोर रूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरामरण भय हूं हूं फट् स्वाहा। अनंताघोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोर रूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरामरण भय हूं हूं फट् स्वाहा। अनंताघोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोर रूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरामरण भय हूं हूं फट् स्वाहा। अनंताघोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर। अघोररूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरामरण भय हूं हूं फट् स्वाहा। अनंताघोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोररूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरामरण भय हूं हूं फट् स्वाहा। अनंताघोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोररूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरामरण भय हूं हूं फट् स्वाहा। अनंताघोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोररूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरामरण भय हूं हूं फट् स्वाहा। अनंताघोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोररूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरामरण भय हूं हूं फट् स्वाहा। अनंताघोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोररूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरामरण भय हूं हूं फट् स्वाहा। अनंताघोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय। हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोररूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरामरण भय हूं हूं फट् स्वाहा। अनंताघोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोररूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरामरण भय हूं हूं फट् स्वाहा। अनंताघोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोररूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरामरण भय हूं हूं फट् स्वाहा। अनंताघोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोररूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरामरण भय हूं हूं फट् स्वाहा। अनंताघोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोररूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरामरण भय हूं हूं फट् स्वाहा। अनंताघोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोररूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरामरण भय हूं हूं फट् स्वाहा। अनंताघोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय। अपस्मारे भूत बेताले डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोर रूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरा मरण भय हूं हूं फट् स्वाहा। अनंता घोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मारे भूत बेताले डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोर रूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरा मरण भय हूं हूं फट् स्वाहा। अनंता घोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मारे भूत बेताले डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोर रूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरा मरण भय हूं हूं फट् स्वाहा। अनंता घोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मारे भूत बेताले डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोर रूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरा मरण भय हूं हूं फट् स्वाहा। अनंता घोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मारे भूत बेताले डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोर रूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरा मरण भय हूं हूं फट् स्वाहा। अनंता घोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मारे भूत बेताले डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोर रूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरा मरण भय हूं हूं फट् स्वाहा। अनंता घोर ज्वर मरण भय क्षय कुष्ठव्याधिविनाशाय शाकिनी डाकिनी ब्रह्मराक्षस दैत्यदानवबन्धनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोर रूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरा मरण भय हूं हूं फट् स्वाहा। अनंता घोर ज्वर मरण भय क्षय कुष्ठव्याधिविनाशाय शाकिनी डाकिनी ब्रह्मराक्षस दैत्यदानवबन्धनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोर रूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरा मरण भय हूं हूं फट् स्वाहा। अनंता घोर ज्वर मरण भय क्षय कुष्ठव्याधिविनाशाय शाकिनी डाकिनी ब्रह्मराक्षस दैत्यदानवबन्धनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोर रूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरा मरण भय हूं हूं फट् स्वाहा। अनंता घोर ज्वर मरण भय क्षय कुष्ठव्याधिविनाशाय शाकिनी डाकिनी ब्रह्मराक्षस दैत्यदानवबन्धनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोर रूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरा मरण भय हूं हूं फट् स्वाहा। अनंता घोर ज्वर मरण भय क्षय कुष्ठव्याधिविनाशाय शाकिनी डाकिनी ब्रह्मराक्षस दैत्यदानवबन्धनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोर रूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरा मरण भय हूं हूं फट् स्वाहा। अनंता घोर ज्वर मरण भय क्षय कुष्ठव्याधिविनाशाय शाकिनी डाकिनी ब्रह्मराक्षस दैत्यदानवबन्धनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोर रूपाय रथ रथ तंत्र तंत्र चट चट कह कह कह। मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरामरण भय हूं हूं फट् स्वाहा। अनंता घोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोर रूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरामरण भय हूं हूं फट् स्वाहा। अनंता घोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोर रूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरामरण भय हूं हूं फट् स्वाहा। अनंता घोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोर रूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरामरण भय हूं हूं फट् स्वाहा। अनंता घोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोर रूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरामरण भय हूं हूं फट् स्वाहा। अनंता घोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा। ॐ ह्रां ॐ ह्रीं ॐ हूं स्फुर अघोर रूपाय रथ रथ तंत्र तंत्र चट चट कह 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 मद मद दहन दाहनाय श्री अघोरास्त्र मूल मंत्र जरामरण भय हूं हूं फट् स्वाहा। अनंता घोर ज्वर मरण भय क्षय कुष्ठ व्याधि विनाशाय शाकिनी डाकिनी ब्रह्म राक्षस दैत्य दानव बंधनाय अपस्मार भूत बेताल डाकिनी शाकिनी सर्वग्रह विनाशाय मंत्रकोटि प्रकटाय परविद्योच्छेदनाय हूं हूं फट् स्वाहा।